श्री हरये नमः श्री हरये नमः गोपिका जीवन स्मरणम्। अथ चतुर्थोऽध्याय राजोवाच देवासुरनृणां सर्गः नागानां मृगपक्षिणां सामासिकस्त्वया प्रोक्तः यस्तु स्वायं भुवोऽन्तरे तस्यैव व्यासमिच्छामि ज्ञातुं ते भगवन् यथा अनुसर्गं यथा शक्त्या पसर्च भगवान् परः। सूत उवाच इति सम्प्रश्नमाकर्ण्य राजऋषिः बादरायणिः प्रतिनन्द्य महायोगी जगात मुनिसप्तमः। श्रीसुग उवाच यदा प्रसेदसः पुत्राः दश प्राचीनवर्गिषः अन्तः समुद्रादुन्मग्नाः ददृशुः गां द्रुमैर्वृताम् द्रुमेभ्यः क्रुध्यमानास्ते तपोदीपितमन्यवः मुखतो वाजुमग्निम् ते ससृजुः तद्दिदक्षजाः ताभ्याम् निदह्यमानांस्तान् उपलभ्य गुरुद्वहाः। राजोवाच महान् सोमः मन्युम् प्रशमयम् निवे माद्रुमेभ्यो महाभागाः दीनेभ्यो द्रोक्तुमर्हतेः निवर्धयिषवो यूयम् प्रजानाम् पदयः स्मृताः। अको प्रजापतिपतिः भगवान् हरिरव्ययः वनस्पतीनम् ओषधींश्चेम् ससर्जोर्जमिषम् दिवुः अन्नम् चराणामचरा ह्यपदः पादचारिणाम् अगस्ता हस्तयुक्तानाम् द्विपदाम् चतुष्पदः। यूयम् च पित्रान्वादिष्टाः देवदेवेन चानखाः प्रजासर्गाय हि कथम् वृक्षाम् निर्धत्तुमर्हतेः आतिष्ठत सताम् मार्गम् कोपम् यच्छदीपितम् पित्रा पितामहेनापि जुष्टम् न प्रभितामहैः लोकानाम् पितरौ बन्धून् दृशः पक्ष्मस्त्रिया पतिः पतिप्रजानाम् भिक्षूणाम् गृह्यज्ञानाम् बुधः सुहृदिः अन्तर्देगेषु भूतानाम् आत्मास्ते हरिरीश्वरः सर्वम् तद्भिष्ट्यमीक्षद्धम् एवम् वस्तोषितो ह्यसौ यः समुत्पतितम् देहम् आकाशान्मन्युमल्पणम् आत्मजिज्ञासया यच्छेत् स गुणान् अतिवर्तते ये अलम् दग्धैः द्रुमैर्दीनैः खिलानाम् शिवमस्तु वराम् वार्षीह्येषा वरा कन्या पत्नी त्वे प्रतिगृह्यताम् इत्यामन्त्रे वरारोगः कन्याम् आप्सरसीम् नृपे सोमो राजा गजौ दत्त्वा ते धर्मेणोपजेमिरे तेभ्यस्तस्याम् समभवत् दक्षप्राचेतसखिले यस्य प्रजाविसर्गेण लोका आपूरिताश्रयः यथा वसर्जभूतानि दक्षो दुहितिर्वत्सलः एतसा मनसा चैवेतम् ममावहितः शृणु मनसीवाभजत् पूर्वम् प्रजापतिरिमा प्रजाः देवासुरमनुष्यादि नभस्थलजलौघसः तमबृंहितमालोक्य प्रजासर्गम् प्रजापतिः विन्ध्यपादाम् उपव्रज्ये सोचरति दुष्करम् तवः तत्राघमनुषणम् नाम तीर्थम् पापकरम् परम् उपस्पृश्यानुसवनम् तपसा तोषयद्धरीम् अस्तौषेद्घंसगुह्येन भगवन्तमदोक्षजम् तुभ्यम् तदभिदास्यामि कस्तुष्यति कस्यातुष्यव्यथा हरिः यतो हरिः। प्रजापतिरुवाचे नमः पराजाभिजथानुभूतये गुणत्रजाभासनिमित्तबन्धवे अदृष्टदाम्ने गुणतप्तबुद्धिभिः निवृत्तमानाय दधे स्वयं ध्रुवे न यस्य सख्यम् पुरुषो वेति सख्युः सखा वसन् संवसतः पुरेऽस्मिन् गुणो यथा गुणिनो व्यक्तदृष्टेः तस्मै महेशाय नमस्करोमि। देहोऽसवोक्षा मनवो भूतमात्राः नात्वानमन्यम् च विदुः परम् यत् सर्वम् पुमान् वेद गुणांश्चतज्ञः न वेद सर्वज्ञमनन्तमीढे यदोपरामो मनसो नाम रूपस्य दृष्टस्मृतिसन्त्रमोषात् यीयते केवलया स्वसंस्थया हंसाय तद्मै शुचिसत्मने नमः। मनीषिणोऽन्तर्हृदि सन्निवेशितम् स्वशक्तिभिः नवभिश्च त्रिवृद्धिः वह्निम् यथा दारुणि पञ्चदश्यम् मनीषया निष्कर्षन्ति गूढम् स वै ममाशेष विशेषमाया निषेध निर्वाण सुखानुभूतिः स सर्वनामा सत विश्वरूपः प्रसीदताम् अनिरुक्तात्मशक्तिः। यद्यन्निरुक्तम् वदसा निरूपितम् दियाक्षभिर्वा मनसा वोत यस्येम् मा भूत्स्वरूपम् गुणरूपम् हि तत्तत् स वै गुणापाय विसर्गलक्षणः यस्मिन् यतो येन च यस्य यस्मै यद्यो यथा कुरुते कार्यते च परावरेषाम् परमम् प्राक् प्रसिद्धम् तद्ब्रह्म तद्धेतुरनन्यदेकम् यच्छक्तयो वदताम् वादिनाम् वै दिवादसंवादभुवो भवन्ति कुर्वन्ति येषाम् मुहुरात्मोघम् त
तस्मै नमो अनंत गुणाय भूमने अस्तीति नास्तीति च वस्तुनिष्ठयोः एकस्थजोर्भिन्न विरुद्धतन्मयोः अवेक्षितं किंचन योगसांख्ययोः समं परं ह्यनुकूलं बृहत्तत् योऽनुग्रहार्थं भजतां पादमूलं अनामरूपो भगवान् अनन्तः नामानि रूपाणि च जन्मकर्मभिः देजे स मह्यं परमप्रसीदतु यप्राकृतिर्ज्ञानपथैः जनानां यथाशयं देहगतो विभाति यथानिलपार्थिवमाश्रितो गुणं स ईश्वरो मे कुरुतान् मनोरथम् इति स्तुतस्तं स्तुवतः स तस्मिन्नघमर्षणे आविरासीत् कुरुश्रेष्ठ भगवान् भक्तवत्सलः कृतपादः सुपर्णांसे प्रलम्बाष्टमहाभुजः चक्रशङ्खासि चर्मेष धनुःपाशगदाधरः पीतवासाघनश्यामः प्रसन्नवदने क्षणः वनमालानिवीताङ्गः रसश्रीवत्सकौस्तुभः महाकिरीटकटकः स्फुरन्मकरकुण्डलः काञ्चङ्गुलीयवलय नूपुराङ्गदभूषितः त्रैलोक्यमोहनं रूपं बिभ्रत् त्रिभुवनेश्वरः वृतो नारदनं दाद्यैः पार्षदैः सुरयूथभिः स्तूयमानो अनुगायब्धिः सिद्धगन्धर्वचारणैः रूपं तन्महदाश्चर्यं विचक्षागतसाध्वतः न नाम दण्डवद्भूमौ प्रकृष्टाप्ता प्रजापतिः न किञ्चनोदीरयितुमसगत् तीव्रजा मुदा आपूरितमनोद्वारिर्हृतिम्यैव निर्झरैः तं तथा वनतं भक्तं प्रजाकामं प्रजापतिं चित्तज्ञः सर्वभूतानां इदमाह जनार्दनः श्रीभगवानुवाचे प्राचेतसमहाभागे संसिद्धस्तपसा भवान् यदृच्छया मत्परया मदिभावं परङ्गतः प्रीतोऽहं ते प्रजानाथयप्ते यत्ते स्योद्ब्रह्मणं तपः ममैव का ममैष कामो भूतानां यत् भूयासुः विभूतयः ब्रह्मा भवो भवन्तश्च मनवो विबुधेश्वराः विभूतयो मम ह्येता भूतानां भूतिहेतवः तपो मे हृदयं ब्रह्मन् तनुर्विद्या क्रियाकृतिः अङ्गानि क्रतवो जाता धर्म आत्मा सवः सुराः अहमेवासमेवाग्रे नान्यत् किञ्चान्तरं दहिः संज्ञानमात्रमं व्यक्तं प्रसुप्तमेव बिभ्यतः विश्वतः मयि अनन्तगुणे अनन्ते गुणतो गुणविग्रहः यदासि तद एवाद्य स्वजम्भुः समभूदजः सवि यदा महादेवो मम वीर्योपबृंमितः मेणेखिलमिवात्मानम् उद्यतः सर्गकर्मणि अथ मे अभिहितो देवः तपोतप्यत दारुणम् नवविश्वभृतो युष्माण्येनादावृजब्दिभुः एषा पञ्चजनस्याङ्गदुहितावि प्रजापतेः असिक्नी नाम पत्नीत्वे प्रजेशे प्रतिगृह्यताम् मिथुनव्यवाय धर्मस्तं प्रजासर्गमिमम् पुनः मिथुनव्यवाय धर्मिण्यां भूरिशो भावयिष्यसि व्यत्तो तत्तो अधस्तात् प्रजा सर्वा मिथुनी भूयमायजा मधीगजा भविष्यं विहरिष्यं द्विज मे बलिं श्रीसुगौवाचे इत्युक्त्वा मिषतस्तस्य भगवान् विश्वभावनः स्वप्नोपलब्धार्थजीव तत्रैवान्दर्धते हरिः श्रीहरये नमः।